ॐ येनेक्षते शृणोतीदम् जिघ्रति व्याकरोति च स्वाद्वस्वादो विजानाति तत्प्रज्ञानमुदीरितम् चतुर्मुखेन्द्रदेवेषु मनुष्याश्वगवादिषु चैतन्यमेकं ब्रह्म अतः प्रज्ञानं ब्रह्ममय्यपि परिपूर्णः परात्मास्मिन् देहे विद्याधिकारिणी बुद्धे साक्षितया स्थित्वा स्फुरन्नहमितीर्यते स्वतः पूर्णः परात्मात्र ब्रह्मशब्देन वर्णितः अस्मीत्यैक्यपरामर्शस्तेन ब्रह्म भवाम्यहम् एकमेवाद्वितीयम् सन्नामरूपविवर्जितम् सृष्टे पुराधुनाप्यस्य तादृत्वम् तदितीर्यते श्रोतुर्देहेन्द्रियातीतम् वस्त्वत्रत्वम् पदेरितम् एकता ग्राह्यते सीति तदैक्यमनुभूयता स्वप्रकाशापरोक्षत्वम् अयमित्युक्तितो मतम् अहङ्कारादिदेहान्तात् प्रत्यगात्मेति गीयते दृश्यमानस्य सर्वस्य जगतस्तत्त्वमीर्यते ब्रह्मशब्देन तद्ब्रह्म स्वप्रकाशात्मरूपकम्।